ॐ श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिः च हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे आदौ तावत् न कवतेर्यङि इत्यत्र यः विचारः अवशिष्यते स्म विगतपाठे सः विचारः पूर्तिं प्रति नीतः। नाम कौति कुवत्योस्तु चोकूयते इत्येव रूपं तत्र भवति, नाम कुत्वं भवत्येव इति। ततः केषाञ्चन धातूनाम् अभ्यासस्य नीगागमविधायकं सूत्रम् अग्रे पठितं। तत्र नीग् वञ्चु स्रंसु ध्वंसु भ्रंसु कसपदपदस्कन्धाम् इति इदं सूत्रं पठितम्। येषाम् अभ्यासस्य नीगागमः स्यात् यङ्यङ्लुकोः इति सूत्रस्य अर्थः दृष्टः। अकितः इत्युक्तेर्नदीर्घः, नाम दीर्घो कितः इत्यत्र यदुक्तं। ततः नलोपः वनी वच्यते, सनी स्रस्यते, दनी ध्वस्यते, बनी भ्रस्यते, चनी कस्यते, पनी पत्यते, पनी पद्यते, चनी स्कद्यते इत्यादीनि सर्वाणि अपि रूपाणि अत्र दृष्टानि। सर्वेषु अपि लकारेषु रूपाणि उक्तानि। ततः नुगतोऽनुनासिकान्तस्य इति सूत्रं पठितं पठ्यमानं च वर्तते। अत्र अनुनासिकान्तस्य अङ्गस्य यः अभ्यासः अदन्तः तस्य नुक् स्यात् इति उक्तं। नुका अनुसारो लक्ष्यते इत्युक्तं, नाम इति पूर्वमुक्तम्। अतः यञ्यम्यते यञ्यम्यते इति अनुनासिकानुस्वारभेदाभ्यां द्विविधानि रूपाणि अत्र भवन्ति। रूपाणि अस्माभिः प्रतिलकारम् उक्तानि। ततः उक्तं तपरत्वसामर्थ्यात् भूतपूर्वदीर्घस्यापि न इति। भामक्रोधे इति अत्र अभ्यासकार्यं यदा कुर्मः तदा ह्रस्वः लभ्यते। नाम ह्रस्वविधान नाम अभ्यासस्य दीर्घस्य ह्रस्वः जायते, परन्तु तादृशोऽपि अत्र नापेक्षितः। मूलावस्थायामेव यः ह्रस्वः वर्तते अभ्यासः, यः अदन्तः वर्तते अभ्यासः, तस्य एव अत्र नुगागमः भवति। अतः बाभाम्यते इत्यादिषु नुगागमः न भवति, अन्यथा बाम्भाम्यते इति अनिष्टं रूपं भवति स्म। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। नन्वभ्यासे ह्रस्वविधानदीर्घस्याभावात् नुगुविधावतः इति तपरकरणं व्यर्थमित्यत आह तपरत्वसामर्थ्यादिति। स्वाभाविक एव यः ह्रस्वः अकारः तस्यैव ग्रहणं, न तु दीर्घादेशभूतस्य ह्रस्वाकारस्य इति। एतदर्थं तपरकरणमिति भावः। बाभाम्यते इति अत्र आकारस्थानिकस्य ह्रस्वविधिसम्पन्नस्य अकारस्य च न नुगिति भावः इति तत्र उक्तम्। ततः अग्रे अधुना अस्माभिः पठनीयम् अस्ति। एतावत् पर्यन्तः व्याख्याभागः, एतावांश्च विशेषः मूले अस्माभिः पठितः। अयं पञ्चमः पाठः यङ् प्रकरणस्य अस्मत्क्रमे प्रवृत्तोऽभूत्। अधुना तावत् अस्माकं क्रमे यङ् प्रकरणस्य अस्य षष्ठः पाठः आरब्धो भवति।
तत्र नुगुतोऽनुनासिकान्तस्य इति सूत्रान्तर्गतत्वेन एव जन् इति धातुः पठ्यमानः अस्ति अग्रे जनीप्रादुर्भावे। तत्र जन् अनुनासिकान्तः वर्तते, अतः अभ्यासस्य नुगागमः भवति अदन्तस्य। परन्तु अयं नुग् नित्यतया न भवति, नाम पूर्वं विहितस्य विकल्पस्य पक्षे अयं नुक् आगत्य तिष्ठति। अतः पूर्वं जन् धातोः विषये कः विशेषः पठितः आसीत् तत् स्मारयति, व्याख्याता च कथयति। पश्यन्तु, जनधातोः यङि नकारस्य आत्वविकल्पं स्मारयति। ये विभाषा इति यकारे परे विकल्पेन जनधातोः आत्वं भवति इत्युच्यते। एवं खलु? तर्हि विकल्पेन आत्वं भवति, यस्मिन् पक्षे आत्वं भवति तस्मिन् पक्षे नुक् न भविष्यति, यस्मिन् पक्षे आत्वं न भवति तस्मिन् पक्षे नुके अवसरः लप्स्यते। एवं खलु? जन् यङ्, यङि परतः आत्वाय निमित्तानि सर्वाणि अपि उपलभ्यन्ते। अतः ज आ य जा या इति जायते, जा इति जायते, जा जा य जा जा या इति भवति। आत्वविधानसामर्थ्यात् अभ्यासहरस्वस्तु न भवति, अन्यथा तत्र आत्वस्य प्रयोजनं न स्यात्। एवं खलु? इति अत्र नैव भवत्येव अभ्यासहरस्वः भवत्येव। पुनः तस्य दीर्घोकितः इत्यनेन दीर्घः जायते, जाजाय इत्येव लभ्यते। एवम् आत्वस्य अन्यत्रापि प्रयोजनानि सन्ति एव। प्रकृते तु पाक्षिकः नुमः, पाक्षिकस्य नुमः प्रवृत्तिः भवतु इत्येतदर्थमपि प्रकृते आत्वस्य चारितार्थ्यमस्ति एव। किञ्च अन्यत्रापि जायते जायेते जायन्ते इत्यादीनि रूपाणि यदा साधितानि तदापि अस्माकं स्पष्टता, नाम आत्वस्य प्रयोजनं तत्रापि दृश्यते एव खलु। अतः आत्वपक्षे आदौ रूपाणि अत्र वदामः वयं। जाजायते जाजायेते जाजायन्ते जाजायसे जाजायेथे जाजायध्वे जाजाये जाजायावहे जाजायामहे। लिटि जाजायाञ्चक्रे, अत्र यस्य हलः इत्येतस्य प्रवृत्तिः भवितुं नार्हति, यतोहि हलः परतः यकारः नास्ति। अस्तु, जाजायाञ्चक्रे जाजायाञ्चक्राते जाजायाञ्चक्रिरे जाजायाञ्चक्रिषे जाजायाञ्चक्राते जाजायाञ्चक्रिढ्वे जाजायाञ्चक्रे जाजायाञ्चक्रिवहे जाजायाञ्चक्रिमहे। लिटि भुविलिटि, तत्र जाजायां बभूव जाजायां बभूवतुः जाजायां बभूवुः जाजायां बभूविथ जाजायां बभूवथुः जाजायां बभूव जाजायां बभूव जाजायां बभूविव जाजायां बभूविम। असिलिटि जाजायामास जाजायामासतुः जाजायामासुः जाजायामासिथ जाजायामासतुः जाजायामास जाजायामास जाजायामासिव जाजायामासिम। लुटि जाजायिता जाजायितारौ जाजायितारः जाजायितासे जाजायितासाथे जाजायिताद्वहे जाजायिताहे जाजायितास्वहे जाजायितास्महे। लृटि जाजायिष्यते जाजायिष्येते जाजायिष्यन्ते जाजायिष्यसे जाजायिष्येथे जाजायिष्यध्वे जाजायिषे जाजायिष्यावहे जाजायिष्यामहे। लोटि जाजायतां जाजायेतां जाजायन्तां जाजायस्व जाजायेतां जाजायध्वं जाजायै जाजायावहै जाजायामहै। लङि अजाजायत अजाजायेताम् अजाजायन्त अजाजायथाः अजाजायेथाम् अजाजायध्वम् अजाजाये अजाजायावहि अजाजायामहि इति लिङि। जाजायेत जाजायेयातां जाजायेरन् जाजायेथाः जाजायेयाथां जाजायेध्वं जाजायेय जाजायेवहि जाजायेमहि।
ततः आशीलिङ्गि जाजायिषीष्ठ जाजायिषीयास्तां जाजायिषीरन् जाजायिषीष्ठाः जाजायिषीयास्तां जाजायिषीढ्वं जाजायिषीय जाजायिषीवहि जाजायिषीमहि। लुङि अजाजायिष्ठ अजाजायिषाताम् अजाजायिषत अजाजायिष्ठाः अजाजायिषाताम् अजाजायिढ्वम् अजाजायिषि अजाजायिष्वहि अजाजायिष्महि। लृङि अजाजायिष्यत अजाजायिष्येताम् अजाजायिष्यन्त अजाजायिष्यथाः अजाजायिष्येताम् अजाजायिष्यध्वम् अजाजायिष्ये अजाजायिष्यावहि अजाजायिष्यामहि। इमानि रूपाणि भवन्ति। ततः जञ्जन्यते इति नुकः पक्षे धातुः भवति। जञ्जन्य इति यङन्तः धातुः भवति। अस्यापि रूपाणि वदामः। तत्र लटि जञ्जन्यते जञ्जन्येते जञ्जन्यन्ते जञ्जन्यसे जञ्जन्येथे जञ्जन्यद्वे जञ्जन्ये जञ्जन्यावहे जञ्जन्यामहे। लिटि जञ्जनाञ्चक्रे अस्मिन् पक्षे यस्य हलः इत्यस्य प्रवृत्तिः भविष्यति। यतोहि हलः परतः यकारः अस्ति, आर्धधातुके परतः एव। परन्तु जञ्जनाञ्चक्रे जञ्जनाञ्चक्राते जञ्जनाञ्चक्रिरे जञ्जनाञ्चक्रिषे जञ्जनाञ्चक्राथे जञ्जनाञ्चक्रिड्वे जञ्जनाञ्चक्रे जञ्जनाञ्चक्रिवहे जञ्जनाञ्चक्रिमहे। भूलिडि जञ्जनां बभूव जञ्जनां बभूवतुः जञ्जनां बभूवुः जञ्जनां बभूविथ जञ्जनां बभूवथुः जञ्जनां बभूव जञ्जनां बभूव जञ्जनां बभूविव जञ्जनां बभूविम। ततः अग्रे असिलिटि जञ्जनामासा जञ्जनामासतुः जञ्जनामासुः जञ्जनामासिथ जञ्जनामासतुः जञ्जनामासा जञ्जनामासा जञ्जनामासिव जञ्जनामासिम। लुटि जञ्जनिता जञ्जनितारौ जञ्जनितारः जञ्जनितासे जञ्जनितासाथे जञ्जनिताद्वे जञ्जनिताहे जञ्जनितास्वहे जञ्जनितास्महे। लृटि जञ्जनिष्यते जञ्जनिष्येते जञ्जनिष्यन्ते जञ्जनिष्यसे जञ्जनिष्येथे जञ्जनिष्यद्वे जञ्जनिष्ये जञ्जनिष्यावहे जञ्जनिष्यामहे। लोटि जञ्जन्यतां जञ्जन्येतां जञ्जन्यन्तां जञ्जन्यस्व जञ्जन्येथां जञ्जन्यध्वं जञ्जन्यै जञ्जन्यावहै जञ्जन्यामहै। ततः लङि अजञ्जन्यता अजञ्जन्येताम् अजञ्जन्यन्ता अजञ्जन्यथाः अजञ्जन्येथाम् अजञ्जन्यध्वम् अजञ्जन्ये अजञ्जन्यावहि अजञ्जन्यामहि। विधिलिङि जञ्जन्येता जञ्जन्येयातां जञ्जन्येरन् जञ्जन्येथाः जञ्जन्येयाथां जञ्जन्येध्वं जञ्जन्येय जञ्जन्येवहि जञ्जन्येमहि। आशीलिङि जञ्जनीषीष्ठ जञ्जनीषीयास्तां जञ्जनीषीरन् जञ्जनीषीष्ठाः जञ्जनीषीयास्तां जञ्जनीषीढ्वं जञ्जनीषीय जञ्जनीषीवहि जञ्जनीषीमहि। लुङि अजञ्जनिष्ठ अजञ्जनिष्ठ अजञ्जनिष्ठाताम् अजञ्जनिष्ठत अजञ्जनिष्ठाः अजञ्जनिष्ठाथाम् अजञ्जनिध्वम् अजञ्जनिषि अजञ्जनिष्वहि अजञ्जनिष्महि। लृङि अजञ्जनिष्यत अजञ्जनिष्येताम् अजञ्जनिष्यन्त अजञ्जनिष्यथाः अजञ्जनिष्येथाम् अजञ्जनिष्यध्वम् अजञ्जनिष्ये अजञ्जनिष्यावहि अजञ्जनिष्यामहि। ततः अग्रे हन् धातोः विषये कश्चन विशेषः उच्यमानः वर्तते। तत्र वार्तिकम् एकं पठ्यते, व्याख्यात्र इङ्गितं क्रियते। घ्नीभाव इति मूले पश्यन्तु। हन्तेर्हिंसायां यङि घ्नीभावो वाच्यः। एवं खलु व्याख्याता कथयति यद्यपि इह ह्नीभावविधावपि अभ्यासाच्च इति कुत्वे हकारस्य घकारस्य सिद्ध्यति, तथापि प्रयत्नलाघवाभावात् प्रक्रियालाघवाच्च घ्नीति घकारोच्चारणमिति भावः। अस्तु, जे घ्नीयते इति व्याख्याता कथयति। जे घ्नीयते वार्तिकं पठितं खलु मूले। हन्ते तस्य कोऽर्थः हन्तेः हिंसायां
यङि घ्नी भावो वक्तव्यः नाम यङि परतः हन् धातोः स्थाने घ्नी इति आदेशः वक्तव्यः, परन्तु हिंसार्थः यदा गम्यमानः भवति तदा हिंसागत्यर्थयोः इति अर्थद्वये खलु धातुः अयं। हिंसार्थे घ्नी भावः वक्तव्यः, अन्यार्थे तु न। व्याख्या कथयति पुनः पुनः अतिशयेन वा हिनस्ति इत्यर्थः। एवं खलु हिंसां करोति इति भावः। वस्तुतः पुनः पुनः अतिशयेन वा हन्ति इति वक्तव्यं, परन्तु स्पष्टतार्थं नाम हिंसार्थः अत्र अस्ति इति कृत्वा व्याख्यात्रा हि धातुना अत्र हिनस्ति इति निर्देशः कृतः तौदादिकस्य। अत्र यङीति विषयसप्तमी यङि विवक्षिते सति इति लभ्यते, तेन द्वित्वस्य परत्वेपि प्रागेव घ्निभावः इति बोध्यम्। अस्तु, तर्हि घ्नी य घ्नी घ्नी य अभ्यासकार्यं घी घ्नी य घि घ्नी य अभ्यासे चर्चा जिघ्नी य गुणो यङ्लुकोः जे घ्नी य इति ञन्तः धातुः अत्र सम्पन्नो भवति। अस्य लटि जे घ्नीयते जे घ्नीयेते जे घ्नीयन्ते जे घ्नीयसे जे घ्नीयेथे जे घ्नीयध्वे जे घ्नीये जे घ्नीयावहे जे घ्नीयामहे लिटि क्री लिटि जे घ्नीयाञ्चक्रे जे घ्नीयाञ्चक्राते जे घ्नीयाञ्चक्रिरे जे घ्नीयाञ्चक्रिषे जे घ्नीयाञ्चक्राथे जे घ्नीयाञ्चक्रिढ्वे जे घ्नीयाञ्चक्रे जे घ्नीयाञ्चक्रिवहे जे घ्नीयाञ्चक्रिमहे भूलिटि जे घ्नीयां बभूव जे घ्नीयां बभूवतुः जे घ्नीयां बभूवुः जे घ्नीयां बभूविथ जे घ्नीयां बभूवथुः जे घ्नीयां बभूव जे घ्नीयां बभूव जे घ्नीयां बभूविव जे घ्नीयां बभूविम असिलिटि जे घ्नीयामास जे घ्नीयामासतुः जे घ्नीयामासुः जे घ्नीयामासिथ जे घ्नीयामासथुः जे घ्नीयामास जे घ्नीयामास जे घ्नीयामासिव जे घ्नीयामासिम लुटि जे घ्नीयिता जे घ्नीयितारौ जे घ्नीयितारः जे घ्नीयितासे जे घ्नीयितासाथे जे घ्नीयिताध्वे जे घ्नीयिताहे जे घ्नीयितास्वहे जे घ्नीयितास्महे लृटि जे घ्नीयिष्यते जे घ्नीयिष्यते जे घ्नीयिष्येते जे घ्नीयिष्यन्ते तत्र जे घ्नीय इति भवति खलु धातु एवम् एवं घ्नीय एवं यस्य हलः इत्यस्य प्रवृत्तिः तर्हि न भवति खलु। अस्तु, लृटि जे घ्नीयिष्यते जे घ्नीयिष्येते जे घ्नीयिष्यन्ते जे घ्नीयिष्यसे जे घ्नीयिष्येथे जे घ्नीयिष्यध्वे जे घ्नीयिष्ये जे घ्नीयिष्यावहे जे घ्नीयिष्यामहे लोटि जे घ्नीयतां जे घ्नीयेतां जे घ्नीयन्तां जे घ्नीयस्व जे घ्नीयेथां जे घ्नीयध्वं जे घ्नीयै जे घ्नीयावहै जे घ्नीयामहै लङि अजे घ्नीयत अजे घ्नीयेताम् अजे घ्नीयन्त अजे घ्नीयथाः अजे घ्नीयेथाम् अजे घ्नीयध्वम् अजे घ्नीये अजे घ्नीयावहि अजे घ्नीयामहि विधिलिङि जे घ्नीयेत जे घ्नीयेयातां जे घ्नीयेरन् जे घ्नीयेथाः जे घ्नीयेयाथां जे घ्नीयेध्वम् जे घ्नीयेय जे घ्नीयेवहि जे घ्नीयेमहि ततः आशीलिङि जे घ्नीयिषीष्ठ जे घ्नीयिषीयास्तां जे घ्नीयिषीरन् जे घ्नीयिषीष्ठाः जे घ्नीयिषीयास्तां जे घ्नीयिषीध्वं जे घ्नीयिषीय जे घ्नीयिषीवहि जे घ्नीयिषीमहि ततः लुङि अजे घ्नीयिष्ठ अजे घ्नीयिषाताम् अजे घ्नीयिषत अजे घ्नीयिष्ठाः अजे घ्नीयिषाथाम् अजे घ्नीयिध्वम् अजे घ्नीयिषि अजे घ्नीयिष्वहि अजे घ्नीयिष्महि लृङि अजे घ्नीयिष्यत अजे घ्नीयिष्येताम् अजे घ्नीयिष्यन्त अजे घ्नीयिष्यथाः अजे घ्नीयिष्येथाम् अजे घ्नीयिष्यध्वम् अजे घ्नीयिष्ये अजे घ्नीयिष्यावहि अजे घ्नीयिष्यामहि समीचीनं। ततः अग्रे
लिटि नैव हिंसायां किम् इति पृच्छमानमस्ति। हिंसार्थे एव घ्नीभावः खलु। जङ्घन्यते इति कथयति। ञङि विवक्षिते क्षन्तव्यः। जङ्घन्यते इति कथयति गर्हितं गच्छति इत्यर्थः। तत्र पूर्वं कश्चन सिद्धान्तः अस्माभिः नैव सूत्रमेव खलु पठितं। सिद्धान्तप्रतिपादनं सूत्रं नित्यं कौटिल्ये गतौ गत्यर्थकात् कौटिल्ये एव यं स्यात् न तु क्रियासंव्यवहारे कुटिलं व्रजति इति वा वृज्यते। परन्तु अत्र व्याख्यात्रा तत्र गर्हितं गच्छति इत्यर्थः इति कुतः उच्यते? लोपसादचारजपजभदः दशगुरुभ्यो भावग्रहायां वस्तुतः अत्र एवं गत्यर्थकः नाम हन् धातोः गत्यर्थकः यस्मिन् पक्षे तस्मिन् पक्षे तु कौटिल्यार्थः खलु द्रष्टव्यः। कुटिलं गच्छति इति वक्तव्यं, यथा कुटिलं व्रजति इति वा व्रज्यते इति। अतः गर्हार्थः तु अत्र न स्यात् इति अहं चिन्तयामि। कुटिलमिति वक्तव्यम् इति व्याख्यातुः कृते नाम इति अत्र स्यात् इति अहं चिन्तयामि। यतोहि नित्यं कौटिल्ये गतौ इति अस्माभिः पूर्वं पठितमेव खलु। गत्यर्थकेभ्यः यं गर्हार्थे गम्यमाने एव भवति इति तु नास्ति खलु। यतोहि अस्माभिः गर्हार्थे तत्र लूपसादाचार जप जभ दः दश गुरुभ्यो भावग्रहायाम् इत्युक्तम्। अस्तु, अतः व्याख्याता अत्र चिन्त्यः इति अहं भावयामि। यतोहि मूले तु तथा किमपि नोक्तं। मूले तु हिंसायां किं जङ्घन्यते इति तावदेव अस्ति। एवं खलु। अस्तु, प्रकृते तत्र हन् धातोः यं हन् य हन् य अभ्यासकार्यं हकारस्य कोहोश्चु इति कुत्वं जष्ट्वं झ हन् य जष्ट्वानन्तरं ज हन् य अभ्यासाच्च इत्यनेन अभ्यासात् उत्तरस्य द्वितीयखण्डस्यापि अभ्यासोत्तरखण्डस्य हकारस्य अपि कुत्वात् घकारः लभ्यते। जघन्य जघन्य इति ञन्तः धातुः अत्र लब्धो भवति। लटि जघन्यते कथम् परन्तु अत्र अयमपि भविष्यति खलु अभ्यासस्य नुगतोनुनासिकान्तस्य इत्यनेन नुगागमः अपि भविष्यति खलु। जङ्घन् स च तेन च अनुस्वारः उपलक्ष्यते इत्युक्तं खलु। अतः परसवर्णम् अपि च तस्य वापदान्तत्वं भवति इति कृत्वा अनुस्वारयुक्तं परसवर्णयुक्तमपि रूपम् अत्र लभ्यते। वयं तु एकविधानि एव रूपाणि वदिष्यामः। जङ्घन्यते इति वदामः। जङ्घन्यते जङ्घन्येते जङ्घन्यन्ते जङ्घन्यसे जङ्घन्येथे जङ्घन्यध्वे जङ्घन्ये जङ्घन्यावहे जङ्घन्यामहे इति परस्मै नैव लिटि तत्र इदं यस्य हलः इति स्मर्तव्यं। यतोहि हलः परतः अत्र यकारः अस्ति अतः। अस्तु, जङ्घनाञ्चकार नैव जङ्घनाञ्चक्रे जङ्घनाञ्चक्राते जङ्घनाञ्चक्रिभे जङ्घनाञ्चक्रिषे जङ्घनाञ्चक्राथे जङ्घनाञ्चक्रिड्भे जङ्घनाञ्चक्रे जङ्घनाञ्चक्रिभे जङ्घनाञ्चक्रिमहे भूलिडि। जङ्घनां बभूव जङ्घनां बभूवतुः जङ्घनां बभूवुः जङ्घनां बभूविथ जङ्घनां बभूवतुः जङ्घनां बभूव जङ्घनां बभूव जङ्घनां बभूविव जङ्घनां बभूविम असिरिडि। जङ्घनामास जङ्घनामासतुः जङ्घनामासुः जङ्घनामासिथ जङ्घनामासतुः जङ्घनामास
जङ्घनामास जङ्घनामासिव जङ्घनामासिम लुटि जङ्घनिता जङ्घनितारौ जङ्घनितारः जङ्घनितासे जङ्घनितासाथे जङ्घनिताद्वै जङ्घनिताहे जङ्घनितास्वहे जङ्घनितास्महे लुटि जङ्घनिष्यते जङ्घनिष्येते जङ्घनिष्यन्ते जङ्घनिष्यसे जङ्घनिष्येथे जङ्घनिष्यद्वै जङ्घनिष्ये जङ्घनिष्यावहे जङ्घनिष्यामहे लोटि जङ्घन्यतां जङ्घन्येतां जङ्घन्यन्तां जङ्घन्यस्व जङ्घन्येतां जङ्घन्यध्वं जङ्घन्यै जङ्घन्यावहै जङ्घन्यामहै लङि अजङ्घन्यत अजङ्घन्येताम् अजङ्घन्यन्त अजङ्घन्यथाः अजङ्घन्येताम् अजङ्घन्यध्वम् अजङ्घन्ये अजङ्घन्यावहि अजङ्घन्यामहि विधिलिङि जङ्घन्येत जङ्घन्येयातां जङ्घन्येरन् जङ्घन्येथाः जङ्घन्येयाथां जङ्घन्येध्वं जङ्घन्येय जङ्घन्येवहि जङ्घन्येमहि लुङि अजङ्घनिशीष्ट अजङ्घनिशीया क्षन्तव्य आशिलिङि अजङ्घनिशीष्ट अजङ्घनिशीयास्ताम् अजङ्घनिशीरन् अजङ्घनिशीष्ठाः अजङ्घनिशीयास्ताम् अजङ्घनिशीध्वम् अजङ्घनिशीय अजङ्घनिशीवहि अजङ्घनिशीमहि लुङि अजङ्घनिष्ठ अजङ्घनिषाताम् अजङ्घनिध्वम् अजङ्घनिषि अजङ्घनिष्वहि नैव पुनः वदामि अजङ्घनिष्ठ अजङ्घनिषाताम् अजङ्घनिषत मध्यमपुरुषे अजङ्घनिष्ठाः अजङ्घनिषाताम् अजङ्घनिध्वम् अजङ्घनिषि अजङ्घनिष्वहि अजङ्घनिष्महि लृङि अजङ्घनिष्यत अजङ्घनिष्येताम् अजङ्घनिष्यन्त अजङ्घनिष्यथाः अजङ्घनिष्येताम् अजङ्घनिष्यध्वम् अजङ्घनिष्ये अजङ्घनिष्यावहि अजङ्घनिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे अधुना तादृशाः धातवः ये ऋदुपदाः भवन्ति तेषाम् अभ्यासस्य रीगागमस्य व्यवस्था उच्यमाना वर्तते। लक्ष्याणि तु वरीवृत्यते नरीनृत्यते इत्यादीनि सन्ति, अग्रे पठिष्यन्ते। सूत्रं पठामः। रीगृदुपधस्य च इति साप्तमिकमिदं सूत्रं भवति। तदेव नुक् नीक् इत्यादि आगमस्थले एव अयमपि आगमः अभ्यासस्य अयमपि आगमः उक्तः वर्तते। नाम तस्मिन्नेव पादे सप्तमाध्यायस्य चतुर्थे पादे 90तमम् इदं सूत्रम्। अत्र प्रथमं पदं भवति रीक् इति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः उदुपधस्य इति द्वितीयं पदं भवति। नैव, द्वितीयं पदं तु ऋदुपधस्य इत्यस्ति, क्षन्तव्यः। तृतीयं पदं भवति च, ऋदुपधस्य इति षष्ठ्यन्तं च इति अव्ययपदम्। ऋदुपधस्य इत्यस्य विग्रहः इत्थं ज्ञेयः। ऋतु उपधा यस्य सः ऋदुपधः तस्य ऋदुपधस्य एवं खलु। ततः व्याख्याता कथयति अग्रे अत्र लोपोऽभ्यासस्य इत्यतः तदनुवृत्तेरिति भावः। नाम मूले उक्तं खलु अभ्यासस्य, ऋदुपधस्य धातोः अभ्यासस्य इति खलु उच्यमानं वर्तते। तर्हि ततः नाम अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इत्यनुवर्तते। यङ्लुकोरिति गुणो यङ्लुकोः इत्यतस्तनुवृत्तेरिति भावः। मूले सूत्रार्थः पठनीयः पूर्णतया। ऋदुपधस्य धातोः अभ्यासस्य रीगागमः स्याद्यङ्लुकोः इत्युच्यते। एवं खलु। तत्र उदाहरणं स्वीक्रियते। वरीवृत्यते इत्यस्ति। व्याख्याता कथयति वृतुवर्तने पूर्वं धातुः पठितः अस्ति। अस्माद् यङि वृत् या इति जायते, उदितस्य सः धातुः। कथयति द्वित्वे वृत् या उरदत्वे। ततः पूर्वं हलादिशेषः एकवारं नैव, हलादिशेषः सकृत् क्रियते चेदपि चलति खलु। उरदत्वे वर्त्
वृत् य हलादिशेषे ववृत् य अभ्यासस्य रीक् वरीवृत् य वरीवृत्या इति अत्र ञन्तः धातुः सम्पन्नो भवति। अस्य रूपाणि वदामः। वरीवृत्यते वरीवृत्येते वरीवृत्यन्ते वरीवृत्यसे वरीवृत्येथे वरीवृत्यध्वे वरीवृत्ये वरीवृत्यावहे वरीवृत्यामहे। यस्य हलः इत्यस्य प्रवृत्तिः भविष्यति, अतः आर्धधातुकलकारेषु तद्मनसि स्थापयामः। लिटि वरीवृताञ्चक्रे वरीवृताञ्चक्राते वरीवृताञ्चक्रिरे वरीवृताञ्चक्रिषे वरीवृताञ्चक्राथे वरीवृताञ्चक्रिड्वे वरीवृताञ्चक्रे वरीवृताञ्चक्रिवहे वरीवृताञ्चक्रिमहे। भुलिटि वरीवृतां बभूव वरीवृतां बभूवतुः वरीवृतां बभूवुः वरीवृतां बभूविथ वरीवृतां बभूवथुः वरीवृतां बभूव वरीवृतां बभूव वरीवृतां बभूविव वरीवृतां बभूविम। असिलिटि वरीवृतामासा वरीवृतामासतुः वरीवृतामासुः वरीवृतामासिथ वरीवृतामासथुः वरीवृतामासा वरीवृतामासा वरीवृतामासिव वरीवृतामासिम। लुटि वरीवृतिता इडागमः अपि भविष्यति खलु। वरीवृतिता वरीवृतितारौ वरीवृतितारः वरीवृतितासे वरीवृतितासाथे वरीवृतिताद्धे वरीवृतिताहे वरीवृतितास्वहे वरीवृतितास्महे। लृटि वरीवृतिष्यते वरीवृतिष्येते वरीवृतिष्यन्ते वरीवृतिष्यसे वरीवृतिष्येथे वरीवृतिष्यध्वे वरीवृतिष्ये वरीवृतिष्यावहे वरीवृतिष्यामहे। लोटि वरीवृत्यतां वरीवृत्येतां वरीवृत्यन्तां वरीवृत्यस्व वरीवृत्येतां वरीवृत्यध्वं वरीवृत्यै वरीवृत्यावहै वरीवृत्यामहै। लङि अवरीवृत्यता अवरीवृत्येताम् अवरीवृत्यन्ता अवरीवृत्यथाः अवरीवृत्येताम् अवरीवृत्यध्वम् अवरीवृत्ये अवरीवृत्यावहि अवरीवृत्यामहि। ततः विधिलिङि वरीवृत्येता वरीवृत्येयातां वरीवृत्येरन् वरीवृत्येधाः वरीवृत्येयाथां वरीवृत्येध्वं वरीवृत्येय वरीवृत्येवहि वरीवृत्येमहि। आशिलिङि वरीवृतिशीष्ट वरीवृतिशीयास्तां वरीवृतिशीरन् वरीवृतिशीष्ठाः वरीवृतिशीयास्थां वरीवृतिशीध्वं वरीवृतिशीय वरीवृतिशीवहि वरीवृतिशीमहि। लुङि अवरीवृतिष्ठ अवरीवृतिषाताम् अवरीवृतिषत अवरीवृतिष्ठाः अवरीवृतिषाथाम् अवरीवृतिध्वम् अवरीवृतिषि अवरीवृतिष्वहि अवरीवृतिष्महि। लृङि अवरीवृतिष्यत अवरीवृतिष्येताम् अवरीवृतिष्यन्त अवरीवृतिष्यथाः अवरीवृतिष्येथाम् अवरीवृतिष्यध्वम् अवरीवृतिष्ये अवरीवृतिष्यावहि अवरीवृतिष्यामहि। एवम् अत्र रूपाणि भवन्ति। समीचीनं। ततः व्याख्याता कथयति नृतेर्यङि नरी नृत्यते इत्यत्र णत्वमाशङ्क्याः क्षुब्नादित्वान् नण इति। एवं खलु। तत्र नरी नृत्यते नाम नरी नृत्यति यङन्तस्य धातोः क्षुब्नादिषु पाठकारणात् प्रकृतिर्णत्वं न भवति। अटुकुमानं व्यवायेपित्यनेन प्राप्तं णत्वं न भवति। नरी नृत्यते एवं सत्यम्। अन्यथा नरी नृत्यते इति अनिष्टं रूपं भवति स्म। अन्या प्रक्रिया वृत्तधातुवदेव भवति। अस्य नृतिगात्रविक्षेपे इति धातोः अपि नृत्यति नृत्यतः नृत्यन्ति इत्यादीनि रूपाणि पूर्वं शिन्विकरणे अस्माभिः पठितानि एव सन्ति। अस्तु। ततः अस्य रूपाणि वदामः। आर्धधातुकलकारेषु यस्य हलः इत्यपि स्मर्तव्यं। लटि नरी नृत्यते नरी नृत्येते नरी नृत्यन्ते नरी नृत्यसे नरी नृत्येथे नरी नृत्यध्वे नरी नृत्ये नरी नृत्यावहे नरी नृत्यामहे। लिडि नरी नृताञ्चक्रे नरी नृताञ्चक्राते नरी नृताञ्चक्रिते नरी नृताञ्चक्रिषे नरी नृताञ्चक्राथे नरी नृताञ्चक्रिड्वे नरी नृताञ्चक्रे नरी नृताञ्चक्रिवहे नरी नृताञ्चक्रिमहे। भुविलिटि नरी नृतां बभूव नरी नृतां बभूवतुः नरी नृतां बभूवुः नरी नृतां बभूविथ नरी नृतां बभूवथुः नरी नृतां बभूव नरी नृतां बभूव नरी नृतां बभूविव नरी नृतां बभूविम। असिलिटि
नरीनृतामासा नरीनृतामासतुः नरीनृतामासुः नरीनृतामासितः नरीनृतामासतुः नरीनृतामासा नरीनृतामासा नरीनृतामासिव नरीनृतामासिमा लुटि नरीनृतिता नरीनृतितारौ नरीनृतितारः नरीनृतितासे नरीनृतितासाथे नरीनृतिताद्वे नरीनृतिताहे नरीनृतितास्वहे नरीनृतितास्महे लृटि नरीनृतिष्यते नरीनृतिष्येते नरीनृतिष्यन्ते नरीनृतिष्यसे नरीनृतिष्येथे नरीनृतिष्यद्वे नरीनृतिष्ये नरीनृतिष्यावहे नरीनृतिष्यामहे लोटि नरीनृत्यतां नरीनृत्येतां नरीनृत्यन्तां नरीनृत्यस्व नरीनृत्येधां नरीनृत्यध्वं नरीनृत्यै नरीनृत्यावहै नरीनृत्यामहै ततः लङि अनरीनृत्यता अनरीनृत्येताम् अनरीनृत्यन्ता अनरीनृत्यथाः अनरीनृत्येधाम् अनरीनृत्यध्वम् अनरीनृत्ये अनरीनृत्यावहि अनरीनृत्यामहि विधिनी नरीनृत्येता नरीनृत्येयातां नरीनृत्येरन् नरीनृत्येधाः नरीनृत्येयाधां नरीनृत्यध्वम् नरीनृत्येया नरीनृत्येवहि नरीनृत्येमहि आशिलिङ्गि नरीनृतीशीष्ट नरीनृतीशीयास्तां नरीनृतीशीरन् नरीनृतीशीष्ठाः नरीनृतीशीयास्तां नरीनृतीशीध्वम् नरीनृतीशीय नरीनृतीशीवहि नरीनृतीशीमहि लुङि अनरीनृतिष्ठ अनरीनृतिषाताम् अनरीनृतिषता अनरीनृतिष्ठाः अनरीनृतिषाताम् अनरीनृतिध्वम् अनरीनृतिषि अनरीनृतिष्वहि अनरीनृतिष्महि लृङि अनरीनृतिष्यता अनरीनृतिष्येताम् अनरीनृतिष्यन्द क्षन्तव्यः मध्यमपुरुषे अनरीनृतिष्यथाः अनरीनृतिष्येताम् अनरीनृतिष्यध्वम् अनरीनृतिष्ये अनरीनृतिष्यावहि अनरीनृतिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः जरीगृह्यते इति अग्रे उच्यते व्याख्याता कथयति ग्रह उपादाने अस्मात् यङि ग्रह यङ् ग्रहिजा इति सम्प्रसारणे गृह यङ् द्वित्वे गृह गृह यङ् उरुतत्वे गर्ह गृह यङ् हलादिशेषे ग गृह यङ् एवं खलु अभ्यासस्य रीक् गरी गृह यङ् तद् अभ्यासस्य कुत्वमपि भविष्यति खलु जरी गृह य एवं खलु अभ्यासस्य च्युत्वं कुहोश्चुः इत्यनेन जकारः आगमिष्यति जरी गृह य समीचीनम् अतः रूपाणि वदामः जरीगृह्य इति धातुः भवति नाम पुनः पुनः गृह्णाति अतिशयेन वा गृह्णाति इति अर्थः लटि जरीगृह्यते जरीगृह्येते जरीगृह्यन्ते जरीगृह्यसे जरीगृह्येथे जरीगृह्यद्वे जरीगृह्ये जरीगृह्यावहे जरीगृह्यामहे लिटि यस्य हलः लिट नाम आर्धातुके यस्य हलः इति स्मर्तव्यं तत्र लिटि क्रीं लिटि जरीगृहान् चक्रे जरीगृहान् चक्राते जरीगृहान् चक्रिरे जरीगृहान् चक्रुषे जरीगृहान् चक्राथे जरीगृहान् चक्रिड्वे जरीगृहान् चक्रे जरीगृहान् चक्रिवहे जरीगृहान् चक्रिमहे भूलिटि जरीगृहां बभूव जरीगृहां बभूवतुः जरीगृहां बभूवुः जरीगृहां बभूविथ जरीगृहां बभूवथुः जरीगृहां बभूव जरीगृहां बभूव जरीगृहां बभूविव जरीगृहां बभूविम असिलिटि जरीगृहामासा जरीगृहामासतुः जरीगृहामासुः जरीगृहामासिथ जरीगृहामासथुः जरीगृहामासा जरीगृहामासा जरीगृहामासिव जरीगृहामासिम लुटि जरीगृहिता जरीगृहितारौ जरीगृहितारः जरीगृहितासे जरीगृहितासाथे जरीगृहिताद्वे जरीगृहिताहे जरीगृहितास्वहे जरीगृहितास्महे लृटि जरीगृहीष्यते जरीगृहीष्येते जरीगृहीष्यन्ते जरीगृहीष्यसे जरीगृहीष्येथे जरीगृहीष्यद्वे
जरीगृहीष्ये जरीगृहीष्यावहे जरीगृहीष्यामहे। लोटी जरीगृह्यतां जरीगृह्येतां जरीगृह्यन्तां जरीगृह्यस्व जरीगृह्येतां जरीगृह्यध्वं जरीगृह्यै जरीगृह्यावहै जरीगृह्यामहै। लुङि अजरीगृह्यत अजरी नैव लङि अजरीगृह्यत अजरीगृह्येताम् अजरीगृह्यन्ताम् अजरीगृह्यथाः अजरीगृह्येताम् अजरीगृह्यध्वम् अजरीगृह्ये अजरीगृह्यावहि अजरीगृह्यामहि। विधिलिङि जरीगृह्येत जरीगृह्येयातां जरीगृह्येरन् जरीगृह्येथाः जरीगृह्येयाथां जरीगृह्येध्वं जरीगृह्येया जरीगृह्येवहि जरीगृह्येमहि। लुङि जरीगृहीषीष्ट जरी नैव आश्लिङि जरीगृहीषीष्ट जरीगृहीषीयास्तां जरीगृहीषीरन् जरीगृहीषीष्ठाः जरीगृहीषीयास्तां जरीगृहीषीढ्वं जरीगृहीषीय जरीगृहीषीवहि जरीगृहीषीमहि। लुङि अजरीगृहिष्ट अजरीगृहिषाताम् अजरीगृहिषत अजरीगृहिष्ठाः अजरीगृहिषाताम् अजरीगृहिढ्वम् अजरीगृहिषे अजरीगृहिष्वहि अजरीगृहिष्महि। लृङि अजरीगृहिष्यत अजरीगृहिष्येताम् अजरीगृहिष्यन्त अजरीगृहिष्यथाः अजरीगृहिष्येताम् अजरीगृहिष्यध्वम् अजरीगृहिष्ये अजरीगृहिष्यावहि अजरीगृहिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति उभयत्रेति मूले उक्तं खलु उभयत्र लत्वं चलीक्लृप्यते इति। तत्र व्याख्याता कथयति कृपधातोः ञङि कृपूसामर्थ्ये इति पूर्वं धातुः पठितः खलु। तत्र क्लुप्ते इति इत्यादीनि रूपाणि पठितानि खलु। अस्तु कृपधातोः ञङि द्वित्वे उरदत्वे रपरत्वे एवं खलु हलादिशेषे रीक् तत् पुनः प्रक्रियामपि वदन्तः गच्छामः। कृपधातोः यङि कृप् य सम्यक् द्वित्वे कृप् कृप् य उरदत्वे कर्प कृप् य रपरत्वे नाम उरदत् रपरत्वे कर्प कृप् य इति आयातं। हलादिशेषे क कृप् य रीक् करी कृप् य अभ्यासकार्यं चरीकृप् य चरीकृप्यते इत्यत्र कथयति कृपोरोलः इति अभ्यासे रेफस्य लकारः एवं खलु। नाम रीगागमलब्धः यः रेफः तस्य लकारः। उत्तरखण्डे ऋकारस्यावयवः यः रेफः तस्य लकारसदृशः इत्यर्थः एवं खलु। अतः स्वरेव सः एवं खलु। अतः चलीक्लृप्यते इति इत्यस्ति। उभयत्र लत्वम् इति विषयः अस्माभिः पूर्वं पठितः वा अथवा कृपोरोलः तत्र एतादृशं व्याख्यानम् अथवा एतादृशी स्थितिः यत्र द्वित्वस्थितिः अस्माकं सविधे लभ्यते स्म तत्रत्यः विषयः स्मर्तव्यः। यतोहि उभयत्र लत्वं नाम एतादृशव्याख्याने नाम तत्र सूत्रे एव तादृशं व्याख्यानं कृतं वा इति एवं खलु। द्वित्वं यद्यपि कृपु इति धातोः लिडादिषु भवेत् खलु चक्लुपे चक्लुपाते आं परन्तु तत्र उभयत्र रेफः न लभ्यते इति अस्ति। तर्हि अत्र नाम अभ्यासः यः वर्तते सोऽपि क्लुबुधातोः एव अवयवः खलु। अतः तत्रापि लत्वं भवेत् इति एतादृशं व्याख्यानं पुरस्कृत्य उभयत्र लत्वम् इति उक्तं स्यात् इति अहं चिन्तयामि।
मदीयस्मिन् चिन्तने भवन्तः किञ्चन परिष्कारं यदि श्रोतारः पश्यन्ति तर्हि अवश्यं कुर्वन्तु इति प्रार्थये। भवतु रूपाणि वदामः। चलीक्लिप्यते चलीक्लिप्येते चलीक्लिप्यन्ते चलीक्लिप्यसे चलीक्लिप्येते चलीक्लिप्यध्वे चलीक्लिप्ये चलीक्लिप्यावहे चलीक्लिप्यामहे। यस्य हलः इति आर्धधातुकुलकार्येषु स्मर्तव्यं। लिटि क्रीं लिटि चलीक्लिपान् चक्रे चलीक्लिपान् चक्राते चलीक्लिपान् चक्रिरे चलीक्लिपान् चक्रिषे चलीक्लिपान् चक्रार्थे चलीक्लिपान् चक्रिड्वे चलीक्लिपान् चक्रे चलीक्लिपान् चक्रिवहे चलीक्लिपान् चक्रिमहे। भुविलिटि चलीक्लिपां बभूव चलीक्लिपां बभूवतुः चलीक्लिपां बभूवुः चलीक्लिपां बभूविध चलीक्लिपां बभूवथुः चलीक्लिपां बभूव चलीक्लिपां बभूव चलीक्लिपां बभूविव चलीक्लिपां बभूविम। असिलिटि चलीक्लिपामास चलीक्लिपामासतुः चलीक्लिपामासुः चलीक्लिपामासिथ चलीक्लिपामासथुः चलीक्लिपामास चलीक्लिपामास चलीक्लिपामासिव चलीक्लिपामासिम। लुटि चलीक्लिपिता चलीक्लिपितारौ चलीक्लिपितारः चलीक्लिपितासे चलीक्लिपितासाथे चलीक्लिपिताध्वे चलीक्लिपिताहे चलीक्लिपितास्वहे चलीक्लिपितास्महे। लृटि चलीक्लिपिष्यते चलीक्लिपिष्येते चलीक्लिपिष्यन्ते चलीक्लिपिष्यसे चलीक्लिपिष्येथे चलीक्लिपिष्यध्वे चलीक्लिपिष्ये चलीक्लिपिष्यावहे चलीक्लिपिष्यामहे। लोटि लृटि उक्तानि। लोटि चलीक्लिप्यतां चलीक्लिप्येतां चलीक्लिप्यन्तां चलीक्लिप्यस्व चलीक्लिप्येतां चलीक्लिप्यध्वं चलीक्लिप्यै चलीक्लिप्यावहि चलीक्लिप्यामहि। विधिलिङ्गि नैव लङि अचलीक्लिप्यता अचलीक्लिप्येताम् अचलीक्लिप्यन्ता अचलीक्लिप्यथाः अचलीक्लिप्येताम् अचलीक्लिप्यध्वम् अचलीक्लिप्ये अचलीक्लिप्यावहि अचलीक्लिप्यामहि। ततः इति लुङि सम्पन्नानि। अधुना विधिलिङ्गि चलीक्लिप्येता चलीक्लिप्येयातां चलीक्लिप्येरन् चलीक्लिप्येथाः चलीक्लिप्येयाथां चलीक्लिप्येध्वं चलीक्लिप्येय चलीक्लिप्येवहि चलीक्लिप्येमहि। आशीर्लिङ्गि चलीक्लिपिशीष्ट चलीक्लिपिशीयास्तां चलीक्लिपिशीरन् चलीक्लिपिशीष्ठाः चलीक्लिपिशीयास्तां चलीक्लिपिशीध्वं चलीक्लिपिशीय चलीक्लिपिशीवहि चलीक्लिपिशीमहि। लुङि अचलीक्लिपिष्ट अचलीक्लिपिषाताम् अचलीक्लिपिषत अचलीक्लिपिष्ठाः अचलीक्लिपिषाथाम् अचलीक्लिपिध्वम् अचलीक्लिपिषि अचलीक्लिपिष्वहि अचलीक्लिपिष्महि। लृङि अचलीक्लिपिष्यत अचलीक्लिपिष्येताम् अचलीक्लिपिष्यन्त अचलीक्लिपिष्यथाः अचलीक्लिपिष्येथाम् अचलीक्लिपिष्यध्वम् अचलीक्लिपिष्ये अचलीक्लिपिष्यावहि अचलीक्लिपिष्यामहि। इति इमानि अत्र भवन्ति रूपाणि। इदानीमग्रे प्रच्छधातोः विषये कञ्चन विशेषं कथयति ग्रन्थकारः। व्याख्याता कथयति नैव व्याख्याता ततः विपूर्वं कञ्चन वचनं कथयति। ननु व्रश्चधातोः यङि वरीवृच्यते इत्यत्र कथम् अभ्यासस्य रीक् एवं खलु। नाम ततः पूर्वं यद्यपि मूले परीपृच्छ्यते इत्यपि अस्ति, प्रायः तत्रापि अयं विचारः सम्बध्यते वा इति द्रष्टव्यं। सम्बध्यते तत्रापि प्रायः। अस्तु, यदि एवमेव आदाय प्रच्छधातोः यङि परीपृच्छ्यते इत्यत्र कथमभ्यासस्य रीक् इति प्रच्छधातोः विषये अपि चिन्तयितुं शक्यते। कुतः कथयति धातोः शकारोपधत्वेन ऋदुपधत्वाभावात्। एवमेव प्रच्छधातोः विषये किम् उक्तं वक्तव्यं? प्रचिच्छ धातोः चकारोपधत्वेन तत्र ऋदुपधत्वाभावात्। एतत् प्रायः सम्प्रसारणानन्तरम् उच्यमानं वर्तते। व्रश्चधातोः सम्प्रसारणं भवति, प्रच्छधातोः अपि सम्प्रसारणं भवति। एवं खलु ब्रहिजावैवति व्यष्टि इत्यनेन।
व्रश्च इत्यत्रापि ग्रहिजावयविव्यष्टि इत्यनेन। एवं खलु। अतः रीगागमः कथं स्यात् इत्यतः आह नाम तत्र वार्तिकमुच्यते। वार्तिकमस्ति एवं रीगृत्वत इति वक्तव्यम् इति। नाम रीगृदुपधस्य च इत्यत्र व्याख्याता कथयति रीगृदुपधस्य च इत्यत्र ऋदुपधस्य इत्यपनीय ऋत्वत इति वक्तव्यम् इत्यर्थः। नाम ऋत्वान् यः धातुः वर्तते तस्य तस्य अभ्यासस्य रीगागमः वक्तव्यः। तथा चेत् ऋतुपधानाम् अभ्यासस्य रीगागमः तु भवत्येव। ऋतुपदाः येन सन्ति, परन्तु तत्र ऋत्वन्तः ऋकारवन्तः ये धातवः सन्ति तेषामपि रीगागमः अभ्यासस्य भविष्यत्येव इति भावः। कथयति ऋत् अस्य अस्ति इति ऋत्वत् तसौ मत्वर्थे इति भत्वात् पदत्वाभावान्न जष्टुम् अस्तु ऋत्वत् इत्यत्र ऋत्वत् इत्यत्र ऋद्वत् इति कुतो नोक्तम् इति तद् वदन्नस्ति तावदेव। अस्तु, अधुना व्याख्याता आदौ परिपृच्छ्यते इत्येतस्मिन् विषये कथयन्नस्ति। सम्यक्। वस्तुतः युक्तं भवति स्म यत् ग्रन्थक्रमम् आश्रित्य एव प्रच्छधातुमादाय एव अवतरणिकायाः उपस्थापनं करोति स्म। यतोहि ग्रन्थे तु आदौ परिपृच्छ्यते इत्यस्ति। एवं खलु। किञ्च एवं भवितुमर्हति टीकाकर्तुः पुरतः यः पाठः कौमुद्याः स्यात् तत्र परिपृच्छ्यते इति आदौ स्यात्, परिपृच्छ्यते इति पश्चात् स्यात् इत्यपि भवितुमर्हति। अस्तु, कथयति परिपृच्छ्यते इति प्रच्छधातोर्यङि का स्थितिः प्रच्छय्या ग्रहिज्यावयविव्यष्टि इति रेफससम्प्रसारणं ऋकारः का स्थितिः सम्प्रसारणञ्च पूर्वरूपमपि भवति खलु। तदेव कथयति पूर्वरूपं किं जायते पृच्छ ऋवर्णः जायते पृच्छ द्वित्वं पृच्छया रपरत्वं रपरत्वं तु भविष्यति, परन्तु ततः पूर्वम् उरदत्वम् इत्यपि खलु वक्तव्यम्। एवं खलु, उरदत्वमपि वक्तव्यम्। अतः उरदत्वं रपरत्वम्। अतः पर्छ पृच्छ या एवं खलु। हलादिशेषः हलादिशेषः रीक् पपृच्छ या परिपृच्छ या वार्तिकद्वारा रीगागमे सति परिपृच्छ्य इति यङन्तः धातुः अत्र सिद्धो भवति। अस्य रूपाणि वदामः। आर्धधातुकलकारेषु यस्य हलः इत्यपि स्मर्तव्यं। लटि परिपृच्छते परिपृच्छेते परिपृच्छन्ते परिपृच्छसे परिपृच्छेथे परिपृच्छेथे परिपृच्छध्वे परिपृच्छे परिपृच्छावहे परिपृच्छामहे। पुनः पुनः अतिशयेन वा पृच्छति इति अर्थः भवति इति वयं जानीमः एव। लिटि क्रीं लिटि परिपृच्छाञ्चक्रे परिपृच्छाञ्चक्राते परिपृच्छाञ्चक्रिरे परिपृच्छाञ्चक्रिषे परिपृच्छाञ्चक्राथे परिपृच्छाञ्चक्रिड्वे परिपृच्छाञ्चक्रिषे परिपृच्छाञ्चक्रिवहे परिपृच्छाञ्चक्रिमहे। भुविलिटि परिपृच्छां बभूव परिपृच्छां बभूवतुः परिपृच्छां बभूवुः परिपृच्छां बभूविथ परिपृच्छां बभूवथुः परिपृच्छां बभूव परिपृच्छां बभूव परिपृच्छां बभूविव परिपृच्छां बभूविम। असिलिटि परिपृच्छामास परिपृच्छामासतुः परिपृच्छामासुः परिपृच्छामासिथ परिपृच्छामासथुः परिपृच्छामास परिपृच्छामास परिपृच्छामासिव परिपृच्छामासिम। लुटि परिपृच्छिता परिपृच्छितारो परिपृच्छितारः परिपृच्छितासे परिपृच्छितासाथे परिपृच्छिताध्वे परिपृच्छिताहे परिपृच्छितास्वहे परिपृच्छितास्महे। लृटि परिपृच्छिष्यते परिपृच्छिष्येते परिपृच्छिष्यन्ते परिपृच्छिष्यसे परिपृच्छिष्येते परिपृच्छिष्यध्वे परिपृच्छिष्ये परिपृच्छिष्यावहे परिपृच्छिष्यामहे। लोटि परिपृच्छतां परिपृच्छेतां परिपृच्छन्तां परिपृच्छस्व परिपृच्छेतां परिपृच्छध्वं परिपृच्छै परिपृच्छावहै परिपृच्छामहै। लङि अपरिपृच्छता अपरिपृच्छेताम् अपरिपृच्छन्त अपरिपृच्छथाः अपरिपृच्छेताम् अपरिपृच्छध्वम् अपरिपृच्छे अपरिपृच्छावहि अपरिपृच्छामहि। विधिलिङि
परीपृच्छेता परीपृच्छेयातां परीपृच्छेरन् परीपृच्छेथाः परीपृच्छेयाथां परीपृच्छेध्वं परीपृच्छेय परीपृच्छेवहि परीपृच्छेमहि लुङि परीपृच्छिषीष्ट परीपृच्छिषीयास्तां परीपृच्छिषीरन् परीपृच्छिषीष्ठाः परीपृच्छिषीयास्तां परीपृच्छिषीढ्वं परीपृच्छिषीय परीपृच्छिषीवहि परीपृच्छिषीमहि इति आशीलिङ्गि। अधुना लुङि अपरीपृच्छिष्ट अपरीपृच्छिषाताम् अपरीपृच्छिषता अपरीपृच्छिष्ठाः अपरीपृच्छिषाताम् अपरीपृच्छिध्वम् अपरीपृच्छिषि अपरीपृच्छिष्वहि अपरीपृच्छिष्महि लृङि अपरीपृच्छिष्यत अपरीपृच्छिष्येताम् अपरीपृच्छिष्यन्त अपरीपृच्छिष्यथाः अपरीपृच्छिष्येताम् अपरीपृच्छिष्यध्वम् अपरीपृच्छिष्ये अपरीपृच्छिष्यावहि अपरीपृच्छिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे वृश्चूच्छेदने ओवृश्चूच्छेदने अत्रापि समानैव प्रक्रिया वर्तते। सम्प्रसारणादिकं रीगागमः सर्वं पूर्ववत् वरीवृश्च्या इति यङन्तो धातुः भवति। अस्य लटिरूपाणि वदामः। वरीवृश्चते व्याख्याता कथयति वरीवृश्चते इति वृश्चधातोर्यङि सम्प्रसारणदित्वादि पूर्ववत् अस्तु। रूपाणि वदामः। वरीवृश्चते वरीवृश्चेते वरीवृश्चन्ते वरीवृश्चसे वरीवृश्चेथे वरीवृश्चद्वे वरीवृश्चे वरीवृश्चावहि वरीवृश्चावहे वरीवृश्चामहे। यस्य हलः इत्यादि आर्धधातुके स्मर्तव्यं। लिटि क्रीलिटि वरीवृश्चाञ्चक्रे वरीवृश्चाञ्चक्राते वरीवृश्चाञ्चक्रिरे वरीवृश्चाञ्चक्रिषे वरीवृश्चाञ्चक्राथे वरीवृश्चाञ्चक्रिड्वे वरीवृश्चाञ्चक्रे वरीवृश्चाञ्चक्रिवहे वरीवृश्चाञ्चक्रिमहे। भूरिटि वरीवृश्चां बभूव वरीवृश्चां बभूवतुः वरीवृश्चां बभूवुः वरीवृश्चां बभूविथ वरीवृश्चां बभूवथुः वरीवृश्चां बभूव वरीवृश्चां बभूव वरीवृश्चां बभूविव वरीवृश्चां बभूविम। असिलिटि वरीवृश्चामासा वरीवृश्चामासतुः वरीवृश्चामासुः वरीवृश्चामासिथ वरीवृश्चामासथुः वरीवृश्चामास वरीवृश्चामासा वरीवृश्चामासिव वरीवृश्चामासिम। लुटि वरीवृश्चिता वरीवृश्चितारौ वरीवृश्चितारः वरीवृश्चितासे वरीवृश्चितासाथे वरीवृश्चिताद्वे वरीवृश्चिताहे वरीवृश्चितास्वहे वरीवृश्चितास्महे। लृटि वरीवृश्चिष्यते वरीवृश्चिष्येते वरीवृश्चिष्यन्ते वरीवृश्चिष्यसे वरीवृश्चिष्येथे वरीवृश्चिष्यद्वे वरीवृश्चिष्ये वरीवृश्चिष्यावहे वरीवृश्चिष्यामहे। लोटि वरीवृश्च्यतां वरीवृश्च्येतां वरीवृश्चन्तां वरीवृश्चस्व वरीवृश्चेतां वरीवृश्चध्वं वरीवृश्च्यै वरीवृश्चावहै वरीवृश्चामहे। लङि अवरीवृश्चता अवरीवृश्चेताम् अवरीवृश्चन्ता अवरीवृश्चथाः अवरीवृश्चेताम् अवरीवृश्चध्वम् अवरीवृश्च्ये अवरीवृश्चावहि अवरीवृश्चामहे। विधिलिङि वरीवृश्चेता वरीवृश्चेयातां वरीवृश्चेरन् वरीवृश्चेथाः वरीवृश्चेयाथां वरीवृश्चेध्वं वरीवृश्चेय वरीवृश्चेवहि वरीवृश्चेमहि। लुङि वरीवृश्चिषीष्ट वरीवृश्चिषीयास्तां वरीवृश्चिषीरन् वरीवृश्चिषीष्ठाः वरीवृश्चिषीयास्तां वरीवृश्चिषीढ्वं वरीवृश्चिषीय वरीवृश्चिषीवहि वरीवृश्चिषीमहि। क्षन्तव्य आशीलिङ्गि एतदासीत्। अधुना लुङि अवरीवृश्चिष्ट अवरीवृश्चिषाताम् अवरीवृश्चिषत अवरीवृश्चिष्ठाः अवरीवृश्चिषाताम् अवरीवृश्चिड्वम् अवरीवृश्चिषि अवरीवृश्चिष्वहि अवरीवृश्चिष्महि। लृङि अवरीवृश्चिष्यत अवरीवृश्चिष्येताम् अवरीवृश्चिष्यन्त अवरीवृश्चिष्यथाः अवरीवृश्चिष्येताम् अवरीवृश्चिष्यध्वम् अवरीवृश्चिष्ये अवरीवृश्चिष्यावहि अवरीवृश्चिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। एवञ्च अद्यतनपाठः अत्रैव अस्माभिः उपसंह्रियते। अग्रे तत्र सम्प्रसारणविधायकं सूत्रमस्ति, तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव समाप्तिं प्रति नीयते। मङ्गलम्। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभ्रविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते यङ् प्रकरणस्यास्य अस्माकं क्रमे एषः षष्ठः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।